ॐ श्री गणेशाय नमः। श्री हनुमान स्तोत्रम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रद स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष सामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित् अंगारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष मृळमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रद स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष सामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित् अंगारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष मृळमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः
ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्तता एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष सामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष मृडमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्तता एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष सामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष मृडमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन
ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्तता एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रद स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष सामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित् अंगारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष मृडमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्तता एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रद स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष सामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित् अंगारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष मृडमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात्
विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्तता। एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं। महतीं श्रियमवाप्नोति यपरो धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रद। स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताश्चक्ष सामगानां कृपाकरः। धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशिष मृडमासो विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्तता। एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं। महतीं श्रियमवाप्नोति यपरो धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रद। स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताश्चक्ष सामगानां कृपाकरः। धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित्। अङ्गारकः महाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशिष मृडमासो विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुराराध्य
भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष श्यामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष मृडमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष श्यामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष मृडमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः
भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रद स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष श्यामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष मृडमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रद स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष श्यामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष
मृळमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रद स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष श्यामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित् अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष मृळमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रद स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्चक्ष श्यामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा अपि भवि क्वचित्
अङ्गारकः महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशिष मृळमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबल पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्यस्तौति च धरासुतं महतीं श्रियमवाप्नोति यः परो धनदो युवा।